नमस्कारः। ज्ञानस्य विषयमादाय श्रीमद्भगवद्गीतामाधृत्य पूर्वस्मिन् पाठे अस्माभिः पठितम्। अद्य तस्य ज्ञानस्य शाखाविषये पठिष्यामः। भारतीय आस्तिकदर्शनान्येव ज्ञानशाखाः सन्ति। यतोहि तत्त्वज्ञानाय एते मार्गाः प्रख्याताः सन्ति। अस्यैव तत्त्वावबोधकरणस्य मार्गाः ज्ञानशाखा इति वक्तुं शक्यते। तत्र भारतीयसंस्कृतौ 6 आस्तिकदर्शनानि प्रसिद्धानि सन्ति। ते एव 6 मार्गाः सन्ति इति वदामः। प्रथमं तावत् सांख्यदर्शनम् अर्थात् सांख्याचार्याणां ज्ञानविषयस्य मार्गः, योगदर्शनं, मीमांसादर्शनं, वेदान्तदर्शनं, वैशेषिकदर्शनं, न्यायदर्शनम्। एतेषां समेषाम् आचार्याणां मार्गाः पृथक् पृथक् भवन्तु नाम, परन्तु तत्त्वावबोधः एक एव। एषु 6 दर्शनेषु द्वयोः एकता प्रायः दृश्यते। यथा सांख्ययोगयोः। गीतायां भगवान् श्रीकृष्णः स्वयं निगदति यत् सांख्ययोगौ पृथग्बालाः प्रवदन्ति न पंडिताः। अर्थात् सांख्ययोगयोः ऐक्यमेव। यतोहि योगः कर्मभागः, सांख्यं च ज्ञानभागः। तथैव मीमांसा वेदान्तयोः ऐक्यं, मीमांसा कर्मभागः, वेदान्तश्च ज्ञानभागः। तथैव न्यायवैशेषिकयोरपि ऐक्यमेव अस्ति। अद्यतनीय अस्माकं कृते पाठनीयाः विषयाः वा पठनीयाः विषयाः सन्ति। सांख्यदर्शनं, योगदर्शनम्। अस्य ये आचार्याः सन्ति तेषाम् आचार्याणां विषये किमपि, तदनन्तरं तेषाम् आचार्याणां जनमतं, तत्त्वावबोधस्य यः सिद्धान्तः तत् अस्माभिः पठनीयम् अस्यां कक्षायाम् अस्ति। प्रथमं तावत् सांख्यदर्शनविषये किमपि पठामः। सांख्यदर्शनं सर्वे जानन्ति यत् भारतीयदर्शनेषु विशिष्टदर्शनमस्ति। संख्याशब्दात् व्युत्पन्नत्वात् इदं सांख्यदर्शनमिति उच्यते। मूलतः सम्यक् ज्ञानस्य दर्शनमिदं वर्तते। प्रकृतिपुरुषयोः विवेकज्ञानमेव अत्र लक्ष्यमस्ति। यत् का नाम प्रकृतिः, को नाम पुरुषः, उभयोश्च कः सम्बन्धः। यतोहि प्रकृत्यैव समस्त सर्गस्य उत्पत्त्यादिर्भवति। अस्मिन् दर्शने 25 तत्त्वानां स्वीकरणं वर्तते। प्रकृतिर्पुरुषयोः द्वैतत्वम् अर्थात् उभयोर्भेदः। तत्त्वं द्वयं, प्रकृतिः पुरुषश्च। अतएव द्वैतमतरूपेण सांख्यदर्शनं बौद्धिकतत्त्वचिन्तनात्मकम् इदं दर्शनम् अस्ति। अस्य मूलतत्त्वं छान्दोग्य, कठ, केन, श्वेताश्वतर इत्यादिषु उपनिषत्सु प्राप्यते। महाभारते, गीतायां चापि अस्य दर्शनस्य तत्त्वं प्राप्यते। यदग्ने रोहितं रूपं तेजसस्तद्रूपं, यच्छुक्लं तदपां यत्कृष्णं, तदन्यस्यापादेय अग्नित्वं, वारंभणं विकारो नामधेयं, त्रीणि रूपानीत्येव सत्यम् इत्यादि छान्दोग्योपनिषदि उक्तम्। इहैवान्तः शरीरे जोऽयं पुरुषः यस्मिन्नेता षोडशकला प्रभवन्ति इति प्रश्नोपनिषदि उक्तमस्ति। एवं प्रकारेण अस्य तत्त्वम् अन्यत्रापि वर्तते। गीतायाम् उक्तम् एषा ते विहिता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो जया पार्थ
कर्मबंधम प्रहास्यसि, अर्थात जया कर्मबंधम प्रहास्यसि। सांख्य दर्शनेन कर्मबंधनस्य मुक्तेः कथनं भगवतः श्रीकृष्णस्य वर्तते। इंद्रियाणि पराण्याहुर इंद्रियेभ्यः परं मनः, मनसस्तु परा बुद्धिर जो बुद्धेः परतस्तुषः। एवं प्रकारेण सांख्य दर्शनस्य तत्त्वं सर्वत्र निगदितमस्ति। पूर्वं यदुक्तं यत् सांख्य दर्शनं योग दर्शनं च उभयोः ऐक्यमस्ति। यत् किमपि निगदितं सांख्ये तत् सिद्धान्तरूपेण तस्यैव प्रयोगरूपेण योगदर्शनम्। अतएव गीतायाम् उक्तं सांख्ययोगौ पृथग्बालाः प्रवदन्ति न पंडिताः, एकमप्यास्थिताः सम्यक् उभयोर्विन्दते फलम्। अर्थात एकेनैव उभयोः फलं विन्दते। यत् सांख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं सांख्यं च योगं च जह पश्यति स पश्यति। अर्थात यदि सांख्य योगयोः पार्थक्यं स्वीक्रियते तर्हि ते पंडिताः न सन्ति अपितु बालाः सन्ति। बालाः पदेन अत्र मूर्खास्तु न, परन्तु पंडितत्वाभाव एव स्वीकर्तुं शक्यते। अस्य सांख्य दर्शनस्य श्रेष्ठाचार्य रूपेण परमाचार्य रूपेण आचार्य कपिलस्य नाम आयाति। तस्य आचार्य कपिलस्य सांख्य प्रवचन सूत्रम सर्वप्रथमं वर्तते। यद्यपि अस्य विषये विद्वत्सु विवादाः सन्ति। आचार्य कपिलः महात्मा बुद्धात् पूर्वम् अभवत्। सांख्य सूत्राणां रचना कदा भवत् इति चिन्तनस्य विषयः। मन्ये तत्र आचार्य ईश्वर कृष्णस्य या सांख्यकारिका वर्तते सा सांख्यकारिका सुप्रसिद्धा वर्तते। सांख्यसूत्रस्य रचना पूर्वम् आसीत्। अस्मिन् विषये नास्ति काचित् विसङ्गतिः। परञ्च या प्रसिद्धिः इदानीं वर्तते सा प्रसिद्धिः सांख्यस्य ईश्वरकृष्ण विरचित सांख्यकारिकया वर्तते। यतो हि आचार्य कपिलस्य सूत्रमिदम् अधुना नोपलभ्यते इति मन्यन्ते अधिकांशतः विद्वांसः। आदिशंकराचार्यैः कुत्रापि सांख्य प्रवचन सूत्रस्य उल्लेखो न विहितः, परन्तु ईश्वरकृष्ण विरचित सांख्यकारिकायाः उल्लेखः बहुधा यत्र तत्र दृश्यते। विशेषतः ईश्वरकृष्ण विरचित सांख्यकारिकायाः एव व्याख्या आचार्य वाचस्पति मिश्रेण कृतं। सर्वतंत्र स्वतंत्रः आचार्य वाचस्पति मिश्रः सांख्य तत्व कौमुदी नामनीं टीकां कृतवान्। एषा टीका सांख्यकारिकायामेव वर्तते। आचार्यः यद्यपि अस्य दर्शनस्य आचार्याः बहवः सन्ति, परन्तु तेषां कपिलः, आसुरी, पंचशिख इत्याद्याचार्याणां नामग्रहणम् अस्ति। सांख्यकारिका एव सांख्यदर्शनस्य प्राचीनतम ग्रन्थरूपेण इदानीं प्राप्यते। अस्मिन् ग्रन्थे 72 संख्याकाः कारिकाः सन्ति। अस्य दर्शनस्य अर्थात सांख्यदर्शनस्य तत्त्वं किं विवेचितम् अत्र। अस्य दर्शनस्य ये आचार्याः अभवन् तेषां मतेन वास्तविकं ज्ञानं किमस्ति तद्विषये इदानीं ज्ञास्यामः किमपि। छात्राः, अत्र सांख्यदर्शने द्वयोः स्वतन्त्रतत्त्वस्य सत्ता वर्तते, प्रकृत्याः पुरुषस्य च। सर्वेषां कार्याणां कारणभूता मूलप्रकृतिरेव। सांख्यदर्शनानुकूलं कार्यकारणज्ञानेनैव प्रकृत्याः सिद्धिर्भवति। कार्यकारणवादः प्रसिद्धो विवेकः सांख्यस्य। समस्त विश्वस्य कारणभूता प्रकृतिरेव, अर्थात प्रकृतेरेव संसारस्य उत्पत्तिर्जायते।
अस्मिन्नेव कारणे समस्त कार्य जातम अव्यक्त रूपेण तिष्ठति। विश्वस्य समस्तं कारणम अस्यामेव प्रकृतौ तिष्ठति। सांख्य दर्शनस्य मूलतत्वं कारणकार्य रूपेण प्रचलति। प्रकृतिः कारणभूता समेषां कार्याणाम्। अत्र सांख्यदर्शने सत्कार्यवादः स्वीकृतः वर्तते। कोऽयं सत्कार्यवादः इति जिज्ञासायां वयं ज्ञास्यामः यत् तत्त्वं किमस्ति। सत्कार्यवाद विषये ज्ञायते सत्कार्यवादः सांख्यदर्शनस्य मूलविषयः। अयमेव सिद्धान्तः प्रकृतिपरिणामवादरूपेणापि ज्ञायते। सृष्टेः समग्रं तत्त्वं प्रलयावस्थायाम् अव्यक्तरूपेण प्रकृतौ विद्यमानं भवति। सर्गावस्थायां कार्यरूपेण प्रकटितं भवति। कार्यं किमपि नवीन सृष्टिर्नास्ति, अपितु कारणस्यैव कार्यरूपेण अभिव्यक्तिरस्ति। सत्कार्यवाद सिद्धये पंचविधयुक्तयः प्रदर्शिताः सन्ति। तत्र असदकरणात्, उपादानग्रहणात्, सर्वसंभवाभावात्, सक्तस्य सक्यकरणात्, कारण भावाच्च एते पंच उपायाः सन्ति। पंचसु प्रथमं तावत् पश्यामि यत् असत् अकरणात् इति किम्। यदि कार्यस्य सत्ता पूर्वतः कारणे न स्यात् तर्हि स असत्। असत् अवस्थायां ख पुष्पवत् ससशृङ्गवदेव तयोः उपस्थितिः स्यात्। अर्थात् कारणे कार्यस्य पूर्वतः सत्ता भवति। यदि कारणे कार्यस्य सत्ता न स्यात् तर्हि तस्मात् कारणात् कदापि तस्य कार्यस्य उत्पत्तिः न स्यात्। यथा ससशृङ्गवत् कि ससस्य शृङ्गः इति केवलं श्रूयते परन्तु नयनगोचरी न भवति। यथा आकाशे भवननिर्माणं न भवितुमर्हति तथैव असत् कार्यस्य उत्पत्तिर्न भवितुमर्हति। द्वितीयमस्ति उपादानग्रहणात्। प्रत्येकं कार्यम् उपादानकारणेन समवायिकारणेन च सम्बद्धं भवति। यदि कारणव्यापारात् पूर्वं कार्यस्य सत्ता न स्यात् तर्हि अविद्यमानकार्यस्य सम्बन्धः उपादानकारणेन कथं भवितुमर्हति। अतः कार्यं सदस्ति। तृतीयं सर्वसंभवाभावात्। उत्पत्तितः प्राक् कार्यस्य सत्ता स्वीकरणीया एव। यदि उत्पत्तितः पूर्वं कार्यस्य सत्ता न स्वीक्रियते तर्हि केनापि कारणेन कस्यापि कार्यस्य उत्पत्तिर्भवितुमर्हति। परन्तु व्यवहारे तथा न दृश्यते। व्यवहारे तु निश्चितकारणेनैव निश्चितकार्यस्योत्पत्तिर्दृश्यते। यथा मृत्तिकया भवति घटनिर्माणं कि यदि कारणे कार्यस्य पूर्वसत्ता न भवेत् तर्हि अन्येनापि कारणेन तस्य कार्यस्य उत्पत्तिर्भवितुमर्हति। एतदेव अस्ति यत् लिखितं सर्वसंभवाभावात्। अर्थात् केनापि कारणेन कस्यापि कार्यस्य उत्पत्तिर्भवितुमर्हति। अतः विचारणीयः यत् कारणे कार्यस्य पूर्वतः एव सत्ता भवति। चतुर्था अस्ति सक्तस्य सक्यकरणात्। किमेतत्? सक्तकरणादेव सक्यकार्यस्योत्पत्तिः सम्भवा वर्तते। अर्थात् यस्मिन् कारणे यस्य कार्यस्य उत्पत्तिशक्तिर्नास्ति तस्मात् कारणात् तस्य कार्यस्य उत्पत्तिर्न भवितुमर्हति। अर्थात् कार्यं बीजरूपेण कारणे तिष्ठति। यदि कार्यं बीजरूपेण कारणे न स्यात्
तर्हि तस्मात् कारणात् तस्य कार्यस्य उत्पत्तिर्न भवितुमर्हति। पंचमः उपायः कारणभावात्। कारणं कार्यञ्च एकस्यैव वस्तुनः रूपद्वयं भवति। कारणं कार्यस्य अव्यक्तावस्था भवति, अर्थात कार्यं बीजरूपेण कारणे तिष्ठति, तस्मिन् काले तत् कार्यं व्यक्तं न भवति अपितु अव्यक्तं भवति। कारणस्य यः स्वभावः स एव कार्यस्यापि भवति। एतेनापि सूच्यते यत् कार्यस्य सत्ता कारणे तिष्ठति। तात्विकरूपेण कार्यं कारणात् अभिन्नमेव भवति। उभयोर्भेदः व्यावहारिक एव न तु पारमार्थिकः। अतः सत्कार्यवादस्य सिद्धिर्भवति। सांख्यदर्शने प्रकृतिरेव अस्य संसारस्य कारणभूता भवति। अतः सांख्यदर्शनधिया प्रकृतिं पश्यामः यत् कारणं प्रकृतिः। सांख्यदर्शने प्रकृतिपुरुषयोः सत्ता स्वीकृता। तत्र या प्रकृतिः सा जडात्मिका, पुरुषश्च चेतनस्वरूपः। एषा प्रकृतिरेव जगतः जननी उत्पादनकर्त्री। अस्याः किमपि कारणं नास्ति, अर्थात समस्त जगतः कारणभूता इयं प्रकृतिः। अस्याः प्रकृतेः किमपि कारणं नास्ति। सृष्टेः आदिकारणत्वात् इयमेव मूलप्रकृतिः। अस्यामेव प्रकृतौ समस्तकार्यजातम् अव्यक्तरूपेण तिष्ठति। अतीन्द्रियत्वात् प्रकृतेः प्रत्यक्षज्ञानं न भवति। कार्यादेव कारणरूपेण तस्याः अनुमानं क्रियते, न तु नेत्राभ्यां दर्शनं भवति। एषा या प्रकृतिः तद्विषये सांख्यकारिकायाम् उक्तं। त्रिगुणम् अविवेकी विषयः सामान्यम् अचेतनं प्रसवधर्मी। प्रकृतिसिद्धये एते हेतवः निगदिताः सन्ति। तत्र भेदानां परिणामात्, द्वितीयं समन्वयात्, तृतीयं शक्तितः प्रवृत्तेश्च। पुनः प्रकृति सिद्धये यत्किमपि उक्तं कारण कार्य विभागात् अविभागात् वैस्वरूप्यस्य, ऐसा कारिका वर्तते। भेदानां परिणामात्, समन्वयात्, शक्तितः प्रवृत्तेश्च, कारण कार्य विभागात् अविभागात् वैस्वरूप्यस्य। द्वितीयं तत्त्वमस्ति सांख्यदर्शने पुरुषः। सांख्यस्य द्वितीयं तत्त्वं यः पुरुषः स चेतनः आत्मतत्त्वं वा। अयं विषयी ज्ञाता अनुभविता। शरीर इंद्रिय बुद्धि अहंकार मनसश्च भिन्नः। पुरुषः चैतन्यस्वरूपः। पुरुष साधनाय सांख्यदर्शने एताः युक्तयः सन्ति। प्रथमं संघात परार्थत्वात्, द्वितीयं त्रिगुणादि विपर्जयात्, तृतीयं अधिष्ठानात्, चतुर्थं भोक्तृत्वात्, पंचमं कैवल्यार्थं प्रवृत्तेश्च। यथा उक्तं सांख्यकारिकायां संघात परार्थत्वात्, त्रिगुणादि विपर्जयाधिष्ठानात्, पुरुषोऽस्ति भोक्तृत्वात्, कैवल्यार्थं प्रवृत्तेश्च। अर्थात एते उपायाः प्रदर्शिताः सन्ति। सांख्ये पुरुषः स्वतन्त्रः सत्तायां, प्रकृतिश्च स्वतन्त्रसत्तायां। प्रकृतिरेव समेषां संसारस्थितवस्तूनां वा समेषां कार्यजातानां मूलकारणभूता वर्तते। कारणकार्ययोः यद् ज्ञानं तद् ज्ञानमेव मूलतत्त्वमत्र वर्तते। कारणे कार्यस्य पूर्वतः सत्ता वर्तते, तद् ज्ञानेनैव सर्वं भवितुमर्हति। अन्यत्
किमपि न भवितुमर्हति सांख्यदर्शनानुसारम्। कार्यकारणयोः यत् योगः, कार्यकारणयोः यत् सम्बन्धः, प्रकृति संसारयोर्मध्ये कार्यकारणसम्बन्धः, तत् ज्ञानमेव मूलज्ञानम् अस्ति। यथा मया पूर्वमेव उक्तं यत् सांख्यदर्शन योगदर्शन उभयोः ऐक्यमस्ति, अतः सांख्येन सह योगसूत्रस्य योगदर्शनस्य विषये पश्यामः। इदानीं योगसूत्रविषयमादाय किमपि ज्ञास्यामः। जानन्ति भवन्तः यत् भारतीयदर्शनेषु योगदर्शनस्य विशिष्टं महत्त्वम् अस्ति। तत्त्वसाक्षात्काराय आत्मसाक्षात्काराय वा योगस्य महिमानं सर्वे स्वीकुर्वन्ति। योगशब्दस्य अर्थः किं भवति? योगो भवति मेलनं। योगः अर्थात् उभयोः वस्तुनोर्मेलनं, परस्परं योजनम्। अतएव उक्तं श्रीमद्भगवद्गीतायां यत् समत्वं योग उच्यते। तत्र गीतायां ज्ञानयोग, भक्तियोग, कर्मयोग, ध्यानयोग इत्यादीनां विश्लेषणं बहुधा वर्तते, परन्तु अत्र तच्चिन्तनं न करिष्यामः, तद्विषये न पठामः। अयि छात्राः, योगदर्शनस्य यदा विषयः समायाति तदा महर्षि पतंजलि विरचित योगदर्शनस्यैव चिन्तनं भवति। अतः इदानीं महर्षि पतंजलि विरचित यत् योगसूत्रं तदेव पश्यामः। यद्यपि योगस्य यत् तत्त्वं महर्षि पतंजलिना निगदितं तत् महर्षि पतंजलेः पूर्वं नासीत् इति तु न वक्तुं शक्यते, परन्तु तेषां तत्त्वानां दर्शनरूपेण व्यवस्थितरूपेण निदर्शनं यत् कृतं तत् महर्षि पतंजलिना एव। सांख्यदर्शनेनैव सम्बद्धमिदं दर्शनं वर्तते इति सर्वे जानन्ति। सांख्ये तत्त्वानां दर्शनं, योगदर्शने ईश्वरस्य सत्ता स्वीकृता वर्तते। यतो हि योगदर्शने बहुधा ईश्वरस्य विषये उक्तं लिखितं च अस्ति। तेन सुस्पष्टं ज्ञायते यत् योगदर्शने ईश्वरस्य सत्ता वर्तते। क्लेश कर्म विपास्यैरपरसम्पुटः पुरुषविशेषः ईश्वरः, ईश्वर प्रणिधानात् तपः स्वाध्यायेश्वर प्रणिधानानि क्रियायोगः इत्यादि स्थानेषु ईश्वर शब्दस्य प्रयोगेन ज्ञायते यत् योगदर्शने ईश्वरस्य सत्ता स्वीकृता वर्तते। इदानीं पश्यामः महर्षि पतंजलेः योगदर्शनं। योगे तत्त्वज्ञानस्य प्राप्तये प्रायोगिक साधनानां विवेचनमस्ति। दर्शनेऽस्मिन् चत्वारः पादाः सन्ति। समाधिपादः, साधनापादः, विभूतिपादः अथ च कैवल्यपादः। तत्र समाधिपादः यत् वर्तते तत्र समाधेः स्वरूपस्य विवेचनं, समाधेः भेदानां विवेचनं, चित्तस्य अचित्तस्य च या वृत्तिः तद्वृत्तीनां च विशेष विवेचनमस्ति। द्वितीयः पादः वर्तते साधनापादः। अस्मिन् पादे क्रियायोगस्य क्लेश निवारणस्य यानि साधनानि तेषां साधनानाम् अथ च योगस्य बहिरंगस्य, अंतरंगस्य न अपितु बहिरंगस्य वर्णनम् अस्ति। तृतीयः पादः वर्तते योगदर्शनस्य विभूतिपादः। अस्मिन् पादे योगस्य यत् अंतरंगं तत्त्वं तस्य विवेचनमस्ति वा योगशक्त्या उत्पन्न विभूतीनां विवेचनं विभूतिपादे वर्तते। यः कैवल्यपादः चतुर्थः
तत्र समाधिसिद्धेः वर्णनमस्ति। योगदर्शनानुसारं समाधिसिद्धिः कैवल्यादेव भवति, न तु अन्येन। अतः योगदर्शने सर्वप्रथमं या समाधिः यदुक्तं यत् कैवल्यादेव भवति, तत्र योगशब्दस्य वा योगदर्शने यत् मूलतत्त्वमस्ति तदस्ति चित्तवृत्तिनिरोधः। तो चित्तवृत्तिनिरोधाय ज्ञातव्यमिदानीं यत् किन्नाम चित्तम्। तो इदानीं चित्तं तद्वृत्तिविषये किमपि ज्ञास्यामः। चित्तवृत्तीनां निरोध एव भवति योगः। योग एव समाधिपदेनापि उच्यते। योग शास्त्रे उक्तं यद् योगश्चित्तवृत्तिनिरोधः, अथ च अन्यत्र उक्तं योगः समाधिः। चित्तस्यार्थः कः? तो चित्तस्यार्थो भवति अंतःकरणं। चित्तम् इन्द्रियमाध्यमेन यदा बाह्यविषयाणां संपर्के आयाति अथवा स्वयमेव मानसविषयाणां संपर्के आयाति तदा स विषयाकारं गृह्णाति। अर्थात यः विषयः तदाकारो भवति। अयम् आकार एव वृत्तिर्भवति। अर्थात चित्तं यस्य बाह्य विषयस्य संपर्के आयाति तद्वत् आकारं गृह्णाति। आकारग्रहणं यदा करोति तो एषा एव स्थितिः चित्तवृत्तिर्भवति। पुरुष चैतन्येन यदा इयं चित्तवृत्तिः प्रकाशिता भवति तदा तद्विषयस्य ज्ञानं भवति। वृत्तयः क्षीणाः भूत्वा संस्कारम् उत्पादयन्ति वा संस्कारस्य आधानं कुर्वन्ति। संस्काराश्च परिपक्वावस्थायाम् अन्यवृत्तीनां रूपग्रहणं कुर्वन्ति। वृत्तिभ्यः संस्कारस्य असंस्कारात् वृत्तीनाम् उत्पत्तिचक्रं सर्वदा क्रमशः प्रचलति। एताः चित्तवृत्तयः पंच प्रकारकाः सन्ति। तदर्थं ज्ञातव्यं यत् प्रमाणं। प्रमाणं किं भवति? सत्यज्ञानं। विपर्ययः मिथ्याज्ञानं यद् भवति तद्भवति विपर्ययः। विकल्पः शब्दज्ञानादुत्पन्नः सत्यवस्तुशून्यज्ञानं तद् विकल्पः, यथा ससशृङ्ग इत्यादयः। निद्रा वर्तते ज्ञानाभावस्वरूपा। अत्र ज्ञानस्य अभावः भवति, परन्तु योगशास्त्रानुसारम् अस्य वृत्तौ नास्ति क्वचित् सन्देहः। यदा पुरुषः बुद्धौ प्रकाशित स्वप्रतिबिम्बेन तादात्म्यं स्थापयति तदा स बद्धजीवरूपेण प्रतीतो भवति। जन्म मरण चक्रे सरति विविधक्लेशम् अनुभवति। चित्तवृत्तिनिरोधादेव क्लेशात् कर्मणो वा मुक्तिर्भवितुमर्हति। अतएव उच्यते यत् योगश्चित्तवृत्तिनिरोधः। अयं योगः अष्टविधाः वर्तन्ते। अष्टांग योग नाम्ना व्यपदिष्टः योगः शरीरेन्द्रियचित्तानां शुद्धये योगशास्त्रे अष्टांग योगस्य विवेचनमस्ति। प्रथमं तावत् यमः, नियमः, आसनं, प्राणायामः, प्रत्याहारः, धारणा, ध्यानं, समाधिश्च। यमः किं? अहिंसा, सत्यम, अस्तेयः, ब्रह्मचर्यम्, अपरिग्रहः। एते यमः यमनाम्ना व्यपदिश्यन्ते। नियमः किं? शौचं, सन्तोषः, तपः, स्वाध्यायः, ईश्वरप्रणिधानम्। आसनं शरीर संयमनम्। ध्यानार्थं तस्यैव आसनस्य उत्तमता येन शरीरस्य सुखं चित्तस्य स्थैर्यं च भवति। अतएव उक्तं स्थिरसुखमासनम्। अर्थात यत्र सुखपूर्वकम् आसनं स्यात् तदेव आसनं। प्राणायामः प्राणवायोः श्वास प्रश्वासयोः संयमनमेव प्राणायाम इत्युच्यते। प्रत्याहारः भवति
इंद्रियाणां संयमनम्। इंद्रियबलेन मानवाः कार्यं कुर्वन्ति। एतेषाम् इंद्रियाणाम् अधीनाः यदा भवन्ति मानवाः तदा स्वबहिर्भूतो भवति मानवः। अतएव योगे वदति यत् इंद्रियाणां संयमनमेव प्रत्याहारः। एते ये पंचांगाः सन्ति ते योगस्य बहिरंग संसाधनानि उच्यन्ते। अन्ये च ये सन्ति ते अंतरंग साधनभूताः सन्ति। यथा धारणा नासाग्रे भवतु, भ्रूमध्ये भवतु, हृत्कमले वा भवतु, बाह्यवस्तुनि इष्टदेवतादौ यच्चित्त नियोजनं तदेव धारणा इत्युच्यते। देशबन्धः चित्तस्य धारणा इत्युच्यते। अग्रे ध्यानं ध्येय वस्तु विषयक चित्तवृत्तयः यदा एकाकार रूपेण प्रवाहिताः भवन्ति तदा भवति ध्यानं। तत्र उक्तमपि प्रत्ययैकतानता ध्यानं। समाधि नाम भवति ध्येय वस्तुनि चित्तस्य विक्षेपरहितैः एकाग्रता भवति समाधि। समाधौ ध्यानं ध्येयस्य आकारं गृह्णाति तदेव अवस्था भवति समाधि। एषा द्विप्रकारिका भवति, संप्रज्ञातरूपेण असंप्रज्ञातरूपेण। इदानीम् अस्य दर्शनस्य यत् किमपि तत्त्वमासीत् मूलतत्त्वं तस्य तत्त्वस्य चर्चा अस्मिन् पाठे अभवत्। अयि छात्राः, पूर्वं तावत् सर्वप्राचीन सांख्यशास्त्र विषये ज्ञानस्य चर्चायाम् अस्मिन् पाठे यथासमयम् अस्माभिः पठितं। सांख्यस्य सहयोगी भवति योगदर्शनं। तस्य योगदर्शनस्य या प्रक्रिया तस्याः प्रक्रियायाः विषये सम्यक् अधीतम् अस्माभिः। इदानीम् अत्रैव पाठोऽयं समाप्तिं याति। अग्रे पुनः न्यायवैशेषिक दर्शनमादाय यत् ज्ञानविषयक चर्चा वर्तते तद्विषये किमपि पठिष्यामो वयम्।